ஓம் நம சிவாய நமக. சனி பிரதோஷத்தின் நன்மைகள். பிரதோஷ நேரங்களில் ஈசனை தரிசிப்பதால் சகல பாவங்களும் விலகி புண்ணியம் சேரும். இந்திரனுக்கு சமமான புகழும் செல்வாக்கும் கிடைக்கும். மேலும் பிரதோஷத்தன்று செய்யப்படும் தானம் அளவற்ற பலனை நமக்கு கொடுக்கும். இந்த சனி பிரதோஷ நாளில் பிரதோஷ நாயகன் சிவபெருமானின் அருளையும் சனிவார நாயகன் ராமரின் அருளையும் சேர்த்து சிவராம ஸ்தோத்திரம். शिवरामाष्टकम्। शिव हरे शिवरामशखे प्रभो त्रिविधतापनिवारण हे विभो। अज जनेश्वर यादव पाहि मां शिव हरे विजयं कुरु मे वरम्। कमललोचन रामदयानिधे हर गुरो गजरक्ष गोपते। शिवतनो भव शङ्कर पाहि मां शिव हरे विजयं कुरु मे वरम्। सुजनरञ्जन मङ्गलमन्दिरं भजति ते पुरुषः परमं पदम्। भवति तस्य सुखं परमाद्भुतं शिव हरे विजयं कुरु मे वरम्। जय युधिष्ठिर वल्लभ भूपते जय जयार्चित पुण्यपयोनिधे। जय कृपामय कृष्ण नमोऽस्तु ते शिव हरे विजयं कुरु मे वरम्। भवविमोचन माधव मापते सुखविमानसहंस शिवारते। जनकजारत राघव रक्ष मां शिव हरे विजयं कुरु मे वरम्। शिव हरे विजयं कुरु मे वरम्। अवनिमण्डलमङ्गलमापते जलदसुन्दर राम रमापते। निगमकीर्तिगुणार्णव गोपते शिव हरे विजयं कुरु मे वरम्। पतितपावन नाममयी लता तव यशो विमलं परिगीयते। तदपि माधव मां किमुपेक्षसे शिव हरे विजयं कुरु मे वरम्। अमरता परदेव रमापते विजयतस्तव नामधनोपमा। मयि कथं करुणार्णव जायते शिव हरे विजयं कुरु मे वरम्। हनुमतः प्रियचापकर प्रभो सुरचरिद्रुतशेखर हे गुरो। मम विभो किमु विस्मरणं कृतं शिव हरे विजयं कुरु मे वरम्। अहरहर्जनरञ्जनसुन्दरं पठति यः शिवरामकृतस्तवं विशति राम रमाचरणाम्बुजे शिव हरे विजयं कुरु मे वरम्। शिव हरे विजयं कुरु मे वरम्। प्रातरुत्थाय यो भक्त्या पठेदेकाग्रमानसः विजयो जायते तस्य विष्णुमाराध्यमाप्नुयात्। इति श्रीरामानन्दविरचितं श्रीशिवरामस्तोत्रम्। ஓம் நம சிவாய நமக. இந்த சனி பிரதோஷ நாளில் கேட்டு அஷ்ட ஐஸ்வர்யங்களையும் பெற்றிடுங்கள். வளமுடன் வாழ்க.